ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 7 श्लोक 2। सः अयं सः अयं सोऽयं विश्वविसर्गदत्तहृदयः विश्वविसर्गदत्तहृदयः सोऽयं विश्वविसर्गदत्तहृदयः सोऽयं विश्वविसर्गदत्तहृदयः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं सम्पश्यमानः स्वयं सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खलु अनवाप्य खल्वनवाप्य बोधं खल्वनवाप्य विश्वविषयं बोधं खल्वनवाप्य विश्वविषयं बोधं खल्वनवाप्य विश्वविषयं चिन्ता आकुलः तस्थिवान् चिन्ताकुलस्तस्थिवान् बोधं खल्वनवाप्य विश्वविषयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तावत्त्वं जगतां पते तप इति एवं हि तप इति एवं हि तप तपेत् एवं हि वैहायसीं तावत्त्वं जगतां पते
तावत्त्वं जगतां पते तप तपेत्येवं हि वैहायसीं तावत्त्वं जगतां पते तप तपेत् एवं हि वैहायसीं तावत्त्वं जगतां पते तप तपेत् एवं हि वैहायसीं तावत्त्वं जगतां पते तप तपेत् एवं हि वैहायसीं वाणीं एनम् अशिश्रवः वाणीम् एनम् अशिश्रवः वाणीम् एनम् अशिश्रवः वाणीमेनमशिश्रवः श्रुतिसुखां वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां कुर्वस्तपः प्रेरणां वाणीमेनामशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां वाणीमेनमशिश्रवश्रुतिसुखां कुर्वस्तपः प्रेरणां वाणीमेनमशिश्रवश्रुतिसुखां कुर्वस्तपः प्रेरणां तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् सोऽयं विश्वविसर्गदत्तहृदय सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणां
सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत्त्वं जगतां पतेतपतपेत् एवं हि वैहायसी वाणीमेनमशिश्रवश्रुतिसुखां कुर्वस्तपः प्रेरणाम् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत्त्वं जगतां पतेतपतपेत् एवं हि वैहायसी वाणीमेनमशिश्रवश्रुतिसुखां कुर्वस्तपः प्रेरणाम् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत्त्वं जगतां पतेतपतपेत् एवं हि वैहायसी वाणीमेनमशिश्रवश्रुतिसुखां कुर्वस्तपः प्रेरणाम्